मानो गुरुणा गरीयसी अधभ्रचेताभिषिच्यते पुरा सवारिभिर्वा ऋषपूरितैरतः आनन्दरूपस्य परस्य पात्रदी रानन्दसन्दायी सुशात्राकृतो सयत आनन्दतीर्थेति पदं गुरूदितं बभूव तस्याच्चनरूपरूपकम् कदाचिदत्रयोपययो यथा सका गोविन्दबुद्धिर्बहुशिष्यसंवृतः अमुष्य शिष्यानुमानशिक्षितास्तदा जिगीषयन् गुरुबुद्धिमुद्धतः विदा सुसाध्येत्यनुमानमत्र तैः प्रायुज्यताशु प्रतिपक्षभीषणम् अखण्डयद्व्यक्तमखण्डधीरिदं सपक्षदक्षपणिनं विराडिवा अतापि मिथ्यामितविमतं मतत्वतो विवादानिर्मुक्तवदित्यवादितैः अनेन सत्यं विमतं मतत्वतो यथा घटानीत्यनुमा न्यगद्यता हेतोरतिव्याप्ति रवानितैर्यदा सकौतुकैस्तूर्णमसावविस्मयः नाशुच्यरूपादिमतं यदन्यतामतं तदित्यादिवदन् जिगायतान् तत्त्वे अप्यतत्त्वे विमतेनुमां वदंस्तदा प्रतिष्ठां प्रतिपादुकः स्वयं विजित्य सर्वान् विदुषः सवास्वसौ जगाम नाम्नाप्यनुमानतीर्थताम् समस्तवादीन्द्र गजप्रभङ्गदश्चरन् वन्यां प्रतिपक्षकाङ्क्षया वेदद्विषां यः प्रथमः समाययौ स वादिसिंहोऽत्र स बुद्धिसागरः